गजाननं भूतगणाधिसेवितं कपित्थजम्बूफलचारुभक्षणम् उमासुतं शोकविनाशकारकं नमामि विघ्नेश्वरपादपङ्कजम्। ॐ महिम्नः पारं ते परमविदुषो यद्य सदृशी स्तुतिर्ब्रह्मादीनामपि तदवसन्नास्त्वयि गिरः अथा वाच्यः सर्वः स्वमतिपरिणामावधिगृह्णात् ममाप्येषस्तोत्रे हरनिरपवादः परिकरः अतीतः पन्थानं तव च महिमा वाङ्मनसयोरतव्यावृत्यायं चकितमविधत्ते श्रुतिरपि सकस्य स्तोतव्यः कतिविधगुणः कस्य विषयः पदे त्वर्वाचीने पतति न मनः कस्य न वचः मधुस्फीता वाचः परममृतं निर्मितवतः स्तव ब्रह्मन् किं वा गपि सुरगुरोर्विस्मयपदं मम त्वेतां वाणी गुणकथनपुण्येन भवतः पुनामीत्यर्थेऽस्मि पुरमथनबुद्धिर्व्यवसिता तवैश्वर्यं यत् जगदुदय रक्षा प्रलयकृ त्रयीवस्तो व्यस्तं तिसृषु गुणभिन्नासु तनुषु अभव्यानामस्मि वरदरमणीयामरमणि विहन्तुं व्याक्रोशि विदधत इहैके जडधियः किमिह किं कार्यः सकलु किमुपायस्त्रिभुवनं किमाधारो धाता सृजति किमुपादान इति च अतर्कैश्वर्ये त्वयि यनवसरदुःस्थो हतधियः कुतर्कोऽयं भाष्ये मुखरयति मोहाय जगतः अजन्मानो किमवयवन्तोऽपि जगता मधिष्ठाकारं किं भवविधिरनादृत्य भवति अनीशो वा कुर्यात् भुवनजनने का परिकरो यतो मन्दस्त्वां प्रत्यमरवरसंसेरतैमे त्रयी साङ्ख्यं योगः पशुपतिमतं वैष्णवमिति प्रभिन्ने प्रस्थाने परमिदमदः पथ्यमिति च रुचीनां वैचित्र्यात् ऋजुकुटिलनानापचजुषां नृणामे को गम्य त्वमसि पयसामर्णवैव महोक्षखट्वाङ्गं परशुरदिनं भस्मफणिनः कपालं चेति यत् तव वरदतन्त्रोपकरणं सुरास्तां तां वृद्धिं विदधति भवद्रुप्रणिहितं न हि स्वात्मारामं विषयमृगतृष्णा भ्रमयति ध्रुवं कश्चित् सर्वं सकलमपरस्त्वाध्रुवमिदं परो द्रव्याद्रव्ये जगति गगति व्यस्तविषये समष्टिः तस्मिन् पुरमथनतैर्विस्मितैव स्तुवञ्जिहेमि त्वां न खलु ननु दृष्टा मुखरता तवैश्वर्यं यत्नात् यदुपरि विरिञ्चिर्हरिरथः परीक्षेतुं
याता वनलमनलस्कन्धवपुषः ततो भक्ति श्रद्धा भरगुरुगृणभ्यां गिरिशय स्वयं तस्थिताभ्यां तावति मनुवृत्तिर्न फलति अयत्नादापाद्य त्रिभुवनमवैरभ्यतिकरं दशास्यो यद्बाहु न वृतरणकण्डो परवशात् शिरः पद्मश्रेणी रचितचरणाम्भोरुहबले स्थिराय स्वद्भक्ति स्त्रीपुरहर विस्फूर्तितमिदम् आमुष्य त्वसेवा समधिगतसारम्भुजवना बलात्कैलासेऽपि त्वदधिवशैक्रमयतः आलभ्या पाताले प्रलसचलिताङ्गुष्ठशिरसि प्रतिष्ठा त्वय्यासि ध्रुवमुपचितो मुह्यति खलः यतीर्थिं सूत्रां नो वरद परमोच्चैरपि सति मधश्चक्रीवाणः परिजनविधेयस्त्रिभुवनः न तच्चित्रं तस्मिन् वरिवसितरित्वच्चरणयोर्न कस्याप्योन्नत्यै भवति शिरसस्य वनतिः अकाण्ड ब्रह्माण्ड क्षयचकितदेवासुरकृपा विधेयस्यासीत्य स्त्रीनयनविषं संवृतवतः सकल्मासः कण्ठे तव न कुरुते नाश्रियमहो विकारोऽपि श्लाघ्यो भुवनभयभङ्गव्यसनिनः असिद्धार्था नैव क्वचिदपि सदेवासुरनरे निवर्तन्ते नित्यं जगति जैनो यस्य विशिखा सपश्यन्निशत्वा नितरसुरसाधारणमभूत् स्मरः स्मर्तव्यात्मा न हि वसि सुपथ्या परिभवः महीपादाघाता व्रजति सहसा संशयपदं पदं विष्णोर्भ्राम्यात् भुजपरिघरोग्नाग्रहगणं मुहूर्त्यौदौश्चं यात्यनिवृतजटाताडिततटा जगद्रक्षायै त्वं नटसि ननु वामैव विभूता वियद्यापीतारा गणगुणितफेनोद्गमरुचिः प्रवाहो वारां यः पृषतलघुदृष्टा शिरसि ते जगद्वीपाकारं जलधिवलयं तेन कृतमे यनेनैवोन्नेयं धृतमहिमदिव्यं तव वपुः रथः क्षोणीयन्ता सददितिरगेन्द्रोदनुरतो रथाङ्गे चन्द्रार्कौ रथचरणपाणिशर इति दिधक्षोस्ते गोयं त्रिपुरतृणमाडाम्बरविधिर्विधेयै क्रीडन्त्यो न खलु परतन्त्रा प्रबुधियः हरिस्ते साहस्रं कमलवलिमाधाय पदयोर्यदेको नेतस्मिन् निजमुदहरन्नेत्रकमलं गतो भक्त्युद्रेकः परिणतिमसौ चक्रवपुषा त्रयाणां रक्षायै त्रिपुरहर जागर्ति जगतां त्रतौ सुप्ते जाग्रत् त्वमसि फलयोगे क्रतुमता क्व कर्म प्रध्वस्तं फलति
पुरुषाराधनमृते अतस्त्वां सम्प्रेक्ष्य क्रतुसुफलदानप्रतिभुवं श्रुतौ श्रद्धां बद्ध्वा कृतपरिकरः कर्मसु जनः क्रियादक्षो दक्षः क्रतुपतिरधीशस्तनुभृता ऋषीणामार्तिञ्च शरणदशदस्यासुरगणा क्रतुभ्रीशस्त्वत्तः क्रतुफलविधानव्यसनिनो ध्रुवं कर्तुः श्रद्धा विदुरमविचाराय हिमका प्रजानाथं नाथ प्रसभमविकं स्वां दुहितरं गतं रोहिद्भूता रिरमयि सुमृष्यस्य वपुषा धनुष्पाणिर्यातं दिवमपि सपत्राकृतममो त्रसन्तं तीद्यापि त्यजति न मृगव्याधरभसः स्वलावण्याशंसा धृतधनुषमह्नाय त्रिनव पुरः प्लुष्टं दृष्ट्वा पुरमथनपुष्पायुधमपि यदि स्त्रैणं देवी यमनिरतदेहार्धघटना दवैति त्वामद्धा बत वरदमुग्धा इव तयः श्मशाने स्वाप्रेण स्मररपि सा च सचरा चिताभस्मालेपः स्रगपिनिकरोति परिकरः अमङ्गल्यं शीलं तव भवतु नामैवमखिलं तथापि स्मत्रीणा वरद परमं मङ्गलमसि मनः प्रत्यग्चित्ते सविधमवधायात्तमरुतः प्रहिष्यद्रोमाणः प्रमदसलिलोसङ्गितदृशः यदा लोक्याह्लादं हृदयैव निमज्यामृतमये दधत्यन्तस्तत्त्वं किमपि यमिनस्तत्किल भवान् त्वमर्कस्त्वं सोमः त्वमसि पवनस्त्वं हुतवः त्वमापस्त्वं व्योमः त्वमुधरणिरात्मा त्वमिति च परीक्षिन्नामेवं त्वयि परिणता बिभ्रतु गिरं न विद्मस्तस्तत्त्वं वयमिह तु यत्त्वं न भवसि त्रयीं तिस्रो वृत्ति स्त्रिभुवनमकोत्रीनपि सुरा नकाराद्यैर्वर्णैः स्त्रिभिरविदधत्तेन विकृति तुरीयं ते धाम ध्वनिभिरवरुन्धानमणुभिः समस्तं व्यस्तं त्वां शरणदगृणाद्योमिति पदं भवः सर्वो रुद्रः पशुपतिरथोग्रासः महान् तथा भीमेशाना द्वितीयविधानाष्टकमिदम् अमुस्मिन् प्रत्येकं प्रविचरति देवश्रुतिरपि प्रियायास्मै धाम्ने प्रणिहितनमस्योऽस्मि भवते नमो निर्दिष्टाय प्रियदवदविष्टाय च नमः क्षोदिष्ठाय स्मरहरमहेष्ठाय च नमो श्रेष्ठाय त्रिनयनयवेष्ठाय च नमः सर्वस्मै ते तदिदमिति सर्वाय च नमः विश्वोत्पत्तौ भवाय नमो नमः प्रबलतमसे तत्संहारे हरा
क्लेशपरिणतिचेतः क्लेशवश्यं क्वचेदां क्वच तव गुणसीमा लङ्घिनी सस्वसिद्धिः इति च पितममन्दीकृत्य मां भक्तिराधाय वरद चरणयोस्ते वाक्यपुष्पोपहारम् असितगिरिसमं स्यात् कज्जलं सिन्धुपात्रे सुरतरुवरशाखा लेखनी पत्रमुर्वी लिखति यदि गृहीत्वा शारदा सर्वकालं तदपि तव गुणानामीशपारं न याति असुरसुरमुनीन्द्रैरर्चितस्येन्दुमौले ग्रथितगुणमहिम्नो निर्गुणस्येश्वरस्य सकलगणवरिष्ठः पुष्पदन्ताभिधानो रुचिरमलघुवृत्तये स्तोत्रमेतच्चकार अहर हर नवद्यं धूर्जटे स्तोत्रमेतत् पठति परमभक्त्या शुद्धचित्तः पुमान्यः स भवति शिवलोके रुद्रतुल्यस्तथात्र प्रचुरतरधनायो पुत्रवान् कीर्तिमाश्च दीक्षादानं तपस्तीर्थं स्नानं यागादिका क्रिया महिम्नस्तव पाठस्य कलां नार्हन्ति षोडशी आसमाप्तमिदं स्तोत्रं सर्वमीश्वरवर्णनम् अनौपम्यं मनोहारी पुण्यं गन्धर्वभाषितं महेशान्नापरो देवो महिम्नो नापरा स्तुतिः अघोरान्नापरो मन्त्रो नास्ति तत्त्वं गुरो परम् नामा सर्वगन्धर्वराजः शिशुशशिधरमौले देवदेवस्य दासः स खलु निजमहिम्नो भ्रष्ट एवास्य रोषात् स्तवनमिदमकार्षे दिव्यदिव्यं महिम्नः सुरवरमुनिपूज्यं स्वर्गमोक्षैकहेतुं पठति यदि मनुष्यः प्राञ्जलिर्नान्यचेता व्रजति शिवसमीपं किन्नरस्तोयमानः स्तवनमिदममोघं पुष्पदन्तप्रणीतं श्रीपुष्पदन्तमुखपङ्कजनिर्गतेन स्तोत्रेण किल्बिषहरेण हरप्रियेण कण्ठस्थितेन पठितेन समाहितेन सुप्रीणितो भवति भूतपतिर्महेशः इत्येषा वाङ्मयी पूजा श्रीमच्छङ्करपादयो अर्पिता तेन देवेशः प्रीयतां मे सदा शिवः यदक्षरं पदं भ्रष्ट मात्राहीनं च यद्भवेत् तत्सर्वं क्षम्यतां देव प्रसीद परमेश्वर। ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य